शुक्लाम्बरधरं विष्णुं शशिवर्णं चतुर्भुजं प्रसन्नवदनं ध्यायेत् सर्वविघ्नोपशान्तये। व्यासं वसिष्ठनप्तारं शाक्ते पौत्रमकल्मषम् पराशरात्मजं वन्दे सुखदान्तं तपोनिधिम्। व्यासाय विष्णुरूपाय व्यासरूपाय विष्णवे नमो वै ब्रह्मनिधये वासिष्ठाय नमो नमः। गुरुर्ब्रह्मा गुरुर्विष्णुः गुरुर्देवो महेश्वरः गुरुर्साक्षात् परब्रह्म तस्मै श्रीगुरवे नमः। सदाशिवसमारम्भां शङ्कराचार्यमध्यमाम् अस्मदाचार्यपर्यन्तां వందే గురు పరంపరాం. శ్రీమన్నారాయణీయము ప్రథమ దశకము. భగవత్ స్వరూప మహత్యం 1వ శ్లోకము. సాంద్రానందావబోధాత్మకనుపమితం కాలదేశావధిభ్యాం నిర్ముక్తం నిత్యముక్తం నిగమశతసహస్రేణ నిర్భాస్యమానం अस्पृष्टं दृष्टमात्रे पुनरुपुरुषार्थात्मकं ब्रह्मतत्त्वं ततावद्भाति साक्षात् गुरुपवनपुरे हन्तभाग्यं जनानाम्। एवं दुर्लभ्यवस्तुन्यपि सुलभतया हस्तलब्धे यदन्यत् तन्वा वाचा धिया वा भजति बत जनः क्षुद्रतैव स्फुटेयम्। एते तावद्भयन्तु स्थिरतरमनसा विश्वपीडापहत्यैः निःशेषात्मानमेनं गुरुपवनपुराधीशमेव श्रयामः। सत्वं यत्तात्पराभ्याम् अपरिकलनतो निर्मलं तेन तावत् भूतैर्भूतेन्द्रियैस्ते वपुरिपितबहुशः श्रूयते व्यासवाक्यम्। तत्स्वच्छाद्वत् यदश्चादितपरसुखचित् गर्भनिर्भासरूपं तस्मिन् धन्या रमन्ते श्रुतिमतिमधुरे सुग्रहे विग्रहे ते। निष्कम्पे नित्यपूर्णे निरवधि परमानन्दपीयूषरूपे निर्लीनानेकमुक्तावळि सुभगतमे निर्मलब्रह्मसिन्धौ। कल्लोलोल्लासतुल्यं खलु विमलतरं सत्त्वमाहुस्तदात्मा कस्मान्नो निष्कलस्त्वं सकल इति वच त्वत्कालस्वेव भूमन्। निर्व्यापारोऽपि निष्कारणमजभजसे यत्क्रियामीक्षणाख्यां तेनेवोदेति लीना प्रकृतिरसति कल्पापि कल्पादिकाले। तस्यासं शुद्धमंसं कमपि तमतिरोधायकं सत्वरूपं सत्वं धृत्वा ददासि स्वमहिमा विभवाकुण्ठवैकुण्ठरूपम्। तत्ते प्रत्यग्रधाराधरा ललितकलायावली केलिकारं लावण्यसैकसारं सुकृती जनदृशां पूर्णपुण्यावतारं। लक्ष्मी निःशङ्खलीलानिलयनः अमृतसन्दसन्तोहमन्तः सिञ्चित् सञ्चिन्तकानां वपुरनुकलये मारुतागारनाधा। कष्टाते सृष्टिचेष्टा
बहुतर भवखेदावह जीवभाजाम् इत्येवं पूर्वमालोचितमजितमया नैव मध्याभिजाने। नो चेज्जीवाः कथं वा मधुरतरमिदं तद्वपुश्चिन्द्रसाद्रम् नेत्रैः सोत्रैश्च पीत्वा परमरससुधाम्भोधिपूरे रमेरन्। नम्राणां सन्निधत्ते सततमपि पुरस्वैर अभ्यर्थितानपि अर्धान् कामानजस्रं वितरति परमानन्दसान्दां गतिं च। निर्दं निःशेषलभ्यो निरवधिकफलः पारिजातो हरे त्वं क्षुद्रं त्वं चक्रवाटी द्रुममभिलषति व्यर्थमर्धिव्रजोऽयम्। कारुण्यात् काममन्यं ददति खलु परे स्वात्मदस्त्वं विशेषात् ऐश्वर्यादिसतेऽन्ये जगति परजने स्वात्मनोऽपीश्वरस्वं। त्वय्युश्चैश्चरारमन्ति प्रतिपदमधुरे चेतनः स्फीतभाग्याः त्वं चात्मा रामयेवेत् अतुलगुणगणाधारसौरे नमस्ते। ऐश्वर्यं शङ्करादीश्वर विनयमनं विश्वतेजोहराणां तेजःसंहारिवीर्यं विमलमपि यशो निःस्पृहैश्चोपगीतम्। अङ्गासङ्गा सदा श्री अखिलविलसिनः क्वापि ते संगवार्ता तद्वातागारवासिन् मुरहर भगवश्चब्दमुख्याश्रयोऽसि।